रामायणे तृतीयः श्लोकः चारित्रेण पठितुम् अर्हति अत्र महोदय चारित्रेण च को युक्त सर्वभूतेषु को हितः विद्वान् कः कस्समर्थस्य कस्यैकप्रियदर्शनः चारित्रेण च कः युक्तः सर्वभूतेषु कः हितः विद्वान् कः कः समर्थः च कः च प्रियदर्शनः कश्चैक प्रियदर्शनः पदव्यजनम् अस्माकं किं भवति सोपानम् अवगमनार्थम् आदौ पदछेदनम् अस्ति अस्ति पदच्छेदनम् आदौ करणीयम् अनन्तरम् अन्वयः पदानाम् अर्थस्य अवगमनम् आवश्यकमस्ति इदानीं पदच्छेदनं करोतु चारित्रेण पदच्छेदनं सम्यक् भगिनि आं महोदय पदच्छेदनं कर्तुमिच्छति आं महोदय चारित्रेण पदच्छेदनं महोदय वाट् शुड् ऐ एक्साक्ट्लि डू फोर् अत्र पदच्छेदनम् इत्युक्ते सन्धिः कः कः कुत्र कुत्र अस्ति इति दृष्ट्वा पदानां पृथक्करणम् चारित्रेण च कः युक्तः सर्वभूतेषु कः हितः विद्वान् कः कः समर्थः च कश्चैक प्रियदर्शनः कः च एक एकप्रियदर्शनः महोदय सम्यक् इति पदच्छेदनं जातम् तर्हि पदानाम् अर्थस्य अवगमनं भवति वा नेति पश्यामः Somebody joined. Can you introduce yourself, please? Somebody joined just now. Okay. Sorry, I didn't unmute it. I am Ilangon from Trichy. I'm studying Sanskrit, so I thought it will be interesting and benefiting for me to join in this course. Yes, sir. स्वागतमस्ति महोदय धन्यवादः भगिनि धन्यवादः सर् इदानीम् अस्माकं रामायणे प्रथमकाण्डे प्रथमसर्गस्य तृतीयश्लोकः श्लोकस्य पठनं प्रचलितमस्ति अत्र श्लोके पदानि सन्ति तेषाम् अत्र पदच्छेदनम् अभवत् पदच्छेदनानन्तरं कर्तव्यमस्ति अन्वयः परन्तु अन्वयार्थम् अन्वयं कर्तुम् आदौ पदानाम् अर्थस्य अवगमनम् आवश्यकं भवति यथा चारित्रेण च कः युक्तः इति पदानि इत्यादीनि पदानि सन्ति तदा तत्र चारित्रेण तत्र चारित्रम् इति पदमस्ति तस्य तृतीयाविभक्त्यन्तरूपं चारित्रेण इति चारित्रम् इत्यस्य अर्थः
न ज्ञायते चेत् कृपया उच्यताम् इदानीं तस्य विश्लेषणं भवति चारित्रम् अर्थात् ज्ञायते सर्वैः चरित्रम् तदेव चारित्रम् तस्य गुणधर्मः इति अनन्तरम् इत्युक्ते चर चर इति धातुना उत्पन्नं पदं चर आचरणम् इति तस्य आचरणं कथमस्ति इति चारित्रम् अनन्तरं च च इति जानीमः कः कः युक्तः युक्तः पदस्य अर्थः अपि युक्तः चारित्रेण च कः युक्तः युक्तः इति अर्थस्य बोधनार्थम् अथवा अर्थं वक्तुं तस्य पर्यायपदस्य प्रयोगः भवतु अथवा तदेव पदं तदेव पदं किं वाक्ये प्रयोगः कर्तुं शक्यते वाक्ये कस्यचित् वाक् कृतः महोदय कृतः युक्तः आम् आम् युक्तः यः स योगः प्राप्तवन्तः युक्त इति पदस्य वाक्ये प्रयोगः कथं भवति अत्र तु श्लोके प्रयोगः अस्ति एव पुनः युक्तः इति इत्युक्ते किम् यः ज्ञानेन कार्यं करोति तत्तु डेफिनेशन् अभवत् परन्तु प्रयोगः उदाहरणम् संयुक्त प्रयुक्त वाक्यं कुत्र अस्ति वाक्यं रचयतु अर्जुनः युद्धयुक्तः किं युक्तः युद्धे युक्तः युद्धे युक्तः स्वयं युक्तः इत्युक्ते किं तत्र तस्य योजनम् अस्ति इति तस्य तत्र सम्बन्धः अस्ति अनन्तरं सर्वभूतेषु इति पदस्य अर्थः महोदय युक्तः इस् एबल् महोदय Actually, more closer word is competent or qualified. Competent or able, is it? Competent. Competent. Okay. Iti. Yojitavan. Am I right? Yojitavan. Yojitavan. Sandarbhaha. Again, able. Are you referring to the shloka's context or somewhere else? No, Mahode. In this, for the word yuktaha, I was trying to understand the meaning. He is able to do something, or is that what yuktaha means? So what is the dhatu atra, dhatu ka? Yuktaha, yuj. Yuj. Ati kriya padam katam bhavati lat lakare. योजयति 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 न योजयति नास्ति युज् युज् युक्ति ऐ डोंट् नो
पश्यतो दत्त धातुकोशं पश्यन्तु यज् योजयति महोदय योजयति न युज्यते इति कर्मणि अस्ति कर्तरि किं रूपं युज्यते युज्यते कर्मणि सुलभं कर्मणि प्रयोगः सुलभः युज्यते इति कर्तरि लट्लकाररूपं न कर्मणि अष्टाध्यायी मध्ये कर्तरि युनक्ति तत् भिन्नधातु भवेत् तत्र युनक्ति कर्तरि लट्लकार महोदय युनक्ति अनन्तरं युनक्ति अनन्तरं युनक्ति इति परस्मैपदिरूपम् अस्ति अनन्तरं आत्मनेपदी युङ्क्ते युङ्क्ते तस्य अर्थः कः अस्ति अर्थः टु बैण्ड् टु रिस्ट्रेन् टु कम्बैन् उभयोः अर्थः समान एव किम् तत्र आत्मनेपदी परस्मैपदी सेम् to restrain, to join, to unite, to apply, to combine. Putra. I saw it in Ashtadhyayi, Mahode. Uvayo artha samana hai nasti. Vijay. Oh. Asta samanam. Yojya. Kim bind? मया उक्तमस्ति तद् भोज्यदार्थं तदा किं युक्तं किं भवति युक्त इति रूपं किं कीदृशरूपम् अस्ति कृदन्तरूपं तत् प्रत्ययः कः अत्र कृतप्रत्ययः कृतप्रत्ययः कदा उदाहरणं किम् अन्यत् उदाहरणं किम् अस्ति कृतप्रत्ययान्तपदम् गतः न गतः तथा युक्तः गम् धातुः गच्छति भवति युज् धातुः युनक्ति युङ्क्ते तदा गतः गम् धातोः गत इत्युक्ते अर्थः कः कस्मिन् अर्थे भवति भूतकाले भूतकाले कर्मणि कर्मणि प्रायेण भूतकाले कर्मणि प्रायेण गतः इति means one who has gone right? Gam means generally go in the meaning of going gataha one who has gone so similarly yukta one who is bound mahoday dhanyavada mahoday sarva bhuteshu ityukte jananti सर्वप्राणिषु सर्वजन्तुषु सर्वेषु भूतेषु कः हितः हितस्य अर्थः कः तत्कार्यं करोति चेत् किं करोति सत्कार्यं सत्कार्यं करोति हितम् इच्छति हितः कः हितः अनन्तरं विद्वान् कः विद्वान् विद्वान् जानन्ति विद्वान् पदं ज्ञानिनः विद्वान् विद्यमान् पण्डितः
पंडितः कः अनन्तरं कः समर्थः समर्थात्र एबल अस्ति समर्थः च कः च एकप्रियदर्शनः एवं प्रियदर्शनः इत्युक्ते किम् He's good to look at. Good to look at. Just delightful. Eka priya darshana. Sundaraha. Drashtum priyaha. Eka priya darshana. Eka eva. Sarveshu bhuteshu eka eva priya darshana. Adhikatamah priya darshana asti iti. इति किम् इदानीं का वार्ता अत्र श्लोकः श्लोकस्य सन्दर्भः कः कः अस्य वक्ता कः श्लोकस्य वचनस्य वक्ता कः नारदः पृच्छति नारदः वाल्मीकिं पृच्छति Or Valmiki is asking Narada. I think it's Valmiki is asking Narada. Yeah. Right? Naradam Prachati. Valmiki and Naradam Prachati. Dani Matra Anvayasya Katanyam Nastyatra. Anvaya Sulabha. Charitra Kevalam Prashna Eva. Charitriyana Chakaha Yuktaha. अत्र पश्यन्तु युक्तः अत्र कः युक्तः केन युक्तः केन गुणेन युक्तः इति तृतीयाभक्तिः तृतीयाभक्तिरूपं प्रयोजितं प्रयुक्तमस्ति अत्र चारित्र्येण इति चारित्र्येण च को युक्तः एण्ड् इङ्ग्लिश् ट्रान्स्लेशन् इस् गुड् Yukta is endowed with charitrena, with good conduct. Chakaha yuktaha, sarva bhuteshu kohitaha iti. Atrapi hitam karoti, sarva bhuteshu hitaha, atrapi saptami bhakti, sarva bhuteshu tasya hita chintana masti, iti. Sarva bhuteshu hitaha. हितः पदं कीदृशरूपमस्ति तान्तरूपम् तान्तरूपं कस्य कस्य हित अवहित महोदय इदानीं तु धातुकोषे धातुकोषे धातुपाठ पाणिनीयधातुपाठे धा धा इति पदं धातु धा धा धातु तथा अवधानं भवति अवधानम् इत्युक्ते धा धातुः धातोः लट्लकारूपं किम् ददाति दधाति दधाति उभयपदे दधाति यथा ददाति अस्ति तथा दधाति तस्यैव धा धातुः बहुत्र प्रयोगे दृश्यते विधानं प्रधानं सावधानं अवधानं इति बहुत्र दृश्यते निधानं निधानिका तस्य क्रान्तरूपम् अस्ति हित इति
अवधानम अवहितम अवहितः तो देव केवलम हितः इति अव अव इति उपसर्ग अस्ति परन्तु केवलम हितः हितः इत्युक्ते इष्ट साधनम अथवा मंगलम करोति इष्टं पूरयति इति हितः अनन्तरं पूर्वं किम् आसीत् पूर्वस्मिन् श्लोके कोनो अस्मिन् सांप्रतं लोके गुणवान् अत्र गुणवान् ततः तस्मात् शब्दात् इदानीं गुणकीर्तनम् आरभ्यते गुणवान् कः वीर्यवान् धर्मज्ञः कः कृतज्ञः कः सत्यवाक्यः कः दृढव्रतः कः एते सर्वे गुणाः कस्मिन् एकस्मिन् पुरुषे विद्यन्ते इति बहवः पुरुषाः लभ्यन्ते कश्चित् गुणवान् भवति कश्चित् वीर्यवान् भवति यस्मिन् वीर्यम् अस्ति सः गुणवान् न भवति यः यस्मिन् गुणः भवति गुणाः भवन्ति सः वीर्यवान् प्रायेण न भवति अथवा केचन गुणाः विद्यन्ते परन्तु एते धर्मज्ञः अपि भवति सर्वज्ञः दृढव्रतः सत्यवाक्यः अनन्तरं चारित्र्येण सः चरित्रवान् अस्ति अनन्तरं सर्वभूतेषु हितं चिन्तयति विद्वान् पण्डितः अपि सर्वशास्त्रविद् अनन्तरं सः समर्थः समर्थः किं कर्तुं समर्थः किमपि कर्तुं समर्थः सर्वं कर्तुं समर्थः कश्च एकप्रियदर्शनः सुन्दरतमः सुन्दरतमः अस्ति द्रष्टुमपि योग्यः इति तस्य प्रश्नः पुनः तत्रैव अनुवर्तते प्रश्नः वाल्मीकेः नारदं प्रति एनिबडि वाण्ट् टु रीड् दिस् सारी महोदय वन् न्यूली जायिन् टुडे गेट् युवर् नेम् अगेन् महोदय अहम् इलङ्गोवन् मम नाम इलङ्गोवन् हा इलङ्गोवन् भवान् पठितुम् इच्छति एतत् श्लोकम् एतत् श्लोकम् अत्र अस्तु महोदय आत्मवाङ्को जितक्रोधो द्युतिमाङ्को द्युतिमाङ्को न श्रूयतः कस्य विप्यादि देवाश्च न्यादरोषस्य संयुते संयुगो संयुगे संयुगे क्षम्यताम् अत्र श्लोकः अस्ति पुनः प्रश्नाः एव गुणाः सन्धिपदच्छेदनं कथं भवति आत्मवान् अनन्तरं पदं किम् अस्ति कः कः अग्रिमं पदं जितक्रोध अनन्तरं द्युतिमान् कः अनन्तरम् अनसूयकः उत्तमम् कस्य विप्यति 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 एक पदम् एकं पदम् देवाः च षष्ठीभक्ति ज्ञातरोषस्य संयुगे संयुगे इदानीं किं भवति प्रश्नाः पुनः प्रथमपङ्क्तौ आत्मवान् कः इति आत्मवान् इत्युक्ते किम् आत्मवान् आत्मज्ञानं प्राप्तवान् आत्मज्ञानं ज्ञातुम् इच्छवान् यथा गुणवान् इत्युक्ते
केवलं गुणवान् इत्युक्ते गुणः यस्मिन् अस्ति उत्तमगुणाः यस्मिन् सन्ति सः गुणवान् अथवा गुणान् यः जानाति सम्यक् सः गुणवान् तथा अत्र आत्मवान् आत्मवान् अत्र आत्मनः विषये जानाति इति भवता उक्तमेव आत्मनः विषये जानाति आत्मवान् अत्र सेल्फ् रिस्ट्रेन्ड् इति कृतम् अस्ति तदपि सम्यक् एव आत्मवान् आत्मनियमनं करोति इति अनन्तरं कः जितक्रोधः इदानीं जितक्रोधः एतत् पदं कथं क्रोधः येन जितः जितक्रोधः क्रोधः येन जित इति जितक्रोध इति समस्तपदमस्ति अत्र जित इति पदं पूर्वमागतमस्ति जितक्रोधः गतक्रोधः क्रोधः येन जितः अनन्तरं जितक्रोधः क्रोधः येन जितः द्युतिमान् द्युतिमान् इत्युक्ते किं वक्तुमिच्छति तेलङ्गवन् महोदय येन सह धिमान् द्युतिमान् येन सह येन येन सह इत्युक्ते द्युतिमान् द्युति अहं न जानामि द्युति इत्युक्ते किम् इति अहं न जानामि येन सह द्वितीय अस्ति शोभते प्रकाशते यत् द्योतते इति द्योतते द्युतिः तथा नक्षत्राणि द्योतन्ते आकाशे अत्र मान् मान् इति प्रत्ययः मान् मान् प्रत्ययः मतु प्रत्ययः कुत्र आगच्छति कदा यथा शक्तिमान् शाणच् नास्ति मतुप् अस्ति दत्तिदान्तः तद्दितान्तपदं तद्दित प्रत्यय कदा भवति कस्मिन् अर्थे शक्तिमान् इत्युक्ते किम् यः शक्ति अस्ति सः शक्तिमान् यस्मिन् शक्तिः अस्ति सः शक्तिमान् इत्युक्ते यस्मिन् सः गुणः अस्ति तत्र मतुप्रत्ययः भवति द्युतिमान् शक्तिमान् द्युतिमान् इत्युक्ते यस्मिन् द्युतिः अस्ति द्युतिः प्रकाशः शोभनं यस्मिन् अस्ति शोभा सः द्युतिमान् कान्तिः इति कान्तिमान् अनन्तरं कः अनसूयकः अनसूयकः किं भवति क्रोध अनसूयक किं भवति यस्मिन् मने असूया न भवति
यस्य मनसि असूया न भवति अनसूयकः। असूया किं भवति? असूया कीदृश गुणः? तस्य अर्थः कः? कोपं क्रोधं कुपितं अन्य वर्धति न इच्छति। अन्य वर्धति न इच्छति। अन्य वर्तनं न इच्छति। ईर्ष्या महोदय? ईर्ष्या असूया किञ्चित् भेदः अस्ति। असूया परगुणेषु दोषं गणयति इति। परगुणे परेषु दोषान् गणयति इति। तेषु अन्येषु कीदृशदोषः विद्यते इति सः गणयति इति। आङ्ग्लभाषायां तत्र किम् एन्वी? एन्वी अस्ति, एन्वी डिपेक्टिङ्ग् वन्स् मेरिट्स् एस् वीक् पायिण्ट्स्। परेषु गुणः भवति, कश्चित् उत्तमविद्यार्थी अस्ति परन्तु एषः कश्चित् तस्मिन्नपि किञ्चित् दोषं द्रष्टुं किं करोति? प्रयत्नं करोति। अनन्तरम् अनसूयकः, अनन्तरं कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे इति। आत्मवान् जतक्रोधः दितिमान् अनसूयक इति पुनः गुणाः कीर्तिताः। अनन्तरं पुनः कीदृश कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे? अर्थः कस्य अर्थं जानन्ति? बिभ्यति भीतः न भयं कस्यापि भीतः बिभ्यति कीदृशरूपम् बिभ्यति इसलिए गच्छति महोदय पठति गच्छति You can look up all of you, this ashtadhyayi.com is there, right? You can easily find it. Suresh Mohde, Kim Bhavati. You can type Bibhyati there directly. Bhayam Anubhavati. Rupam Kim? What is it? Namapadam, Kriyapadam? Bhi dhatu. Bahuvachanam. Lakaraha? Lakaraha. Kartari lat lakaraha. Bibhyati ityukte bhayam anubhavanti. Bibhyati. Bibhyati. इति एकवचनरूपं बिभेति जानन्ति सर्वे जानन्ति अत्र बिभेति भीधातु बिभेति तस्य यथा ददाति भवति तदा बिभेति बहुवचने बिभ्यति बिभ्यति बहुवचनमस्ति प्रथमपुरुष इत्युक्ते तस्य कर्तृपदं किम् अत्र देवः देवाः देवाः बिभ्यति इत्युक्ते देवाः भयम् अनुभवन्ति अथवा त्रस्यन्ति त्रस्यन्ति इति पुनः भयम् अनुभवन्ति देवाः त्रस्यन्ति बिभ्यति कदा
देवाः अपि देवाः शक्तिशालिनः लोकपालाः देवाः अपि बिभ्यन्ति भयम् अनुभवन्ति कदा अनुभवन्ति अग्रे पदानि कानि सन्ति अत्र अग्रे अग्रिमपदम् अग्रे अग्रे पठतु कुमार महोदय अग्रिमं पदं किमस्ति जातरोषस्य जातरोषस्य अनन्तरं संयोगे संयोगे इति पदं मेबि सम् आफ् यू नाट् नो दिस् नाट् बिकास् दिस् आल्सो कमिङ्ग् फ्रम् युग युज् बट् हियर् वि आर् एडिङ्ग् द उपसर्गसं संयुग कम्स् द बेटल् हियर् संयोग युद्धं संयोगे आहत्य किं भवति अत्र वाक्यं कस्य जातरोष कस्य संयुगे जातरोषस्य अथवा कस्य जातरोषस्य संयुगे देवाः बिभ्यति इति प्रश्न कस्य जातरोषस्य इत्युक्ते कः यदा संयुगे युद्धे जातरोषः भवति जातरोष इत्युक्ते यथा जितक्रोधः आसीत् तथा तथा किं भवति जातरोषस्य तस्य अर्थः सन्तोषं भवति पौरुषं कोपः जनति रोष अत्र यथा जितक् प्लस् क्रोधः आसीत् क्रोधः येन जितः आसीत् तथा रोष जातः प्लस् रोष इति रोषः किं भवति गर्वः गर्वं भवति कोपः कोपः यथा क्रोधः अस्ति तद् रोष रुट् रुट् इति नामपदं रोष इति अपि नामपदम् अस्ति मूलतः रुट् रुष रुषा रोष रोष इत्युक्ते क्रोधः रोषः जातरोषः रोषः यस्य जातः सः जातरोषः कुपितः इति क्रुद्धः यः क्रुद्धः अस्ति संयुगे संयुगे यदा सः क्रुद्धः भवति युद्धे यदा सः क्रुद्धः भवति तदा देवाः अपि बिभ्यति देवाः अपि भीताः भवन्ति सः कः इति प्रश्नः पुनः प्रश्नाः अनुवर्तन्ते कस्य बिभ्यति यदा युद्धे सः तिष्ठति कुपितः तदा देवाः अपि तस्य सम्मुखे भीताः भवन्ति पूर्वं सर्वमस्ति चितवान् जितक्रोधः अस्ति जितक्रोधः परन्तु अत्र विरुद्धशब्दाः सन्ति विरुद्धशब्दः जितक्रोधः अपि अस्ति परन्तु जातरोषः अस्ति क्रोधः जितः परन्तु रोषं रोषः जातः इदानीं कथम् जितक्रोधः अस्ति चेत् रोषः कदा क्रोधः कथम् आगच्छति युद्धे सन्दर्भे सन्दर्भे रोषः आवश्यकं युद्धे युद्धे रोषः क्रोधः आवश्यकः इत्युक्ते तस्य क्रोधः तस्य वशे अस्ति क्रोधस्य वशतः नास्ति क्रोधः तस्य वशे अस्ति यदा सः इच्छति तदा क्रोधः आगच्छति यदा न इट् इस् नाट् क्रोधः अपि कारणात् आगच्छति विना कारणं न भवति स
संयोगे युद्धे भवति शत्रु निर्मूलनार्थम शत्रुहननार्थम तदा जातरोषः भवति अस्तु अन्तिमं पठामः इदानीं कपटति जय महोदय पठतु एतदिच्छामयहं श्रोतुं परं कौतूलहं हीमे महर्षत्वं समर्थासि ज्ञातुमेवं विधं नरम् पदच्छेदनं कुमार महोदय एतद् इच्छाम्यहम् इच्छामि अहम् श्रोतुं परं कौतूहलं इमे महर्षे त्वं समर्थोऽसि ज्ञातुम् एवं ज्ञातुमेवम् इदं नरम् समर्थः आसीत् इति अस्ति समर्थः आसीत् एतद् इच्छाम्यहम् अर्थः ज्ञायते वा एतद् इच्छामि अहम् एतद् इच्छाम्यहम् श्रोतुं to hear श्रोतुं to hear किमस्ति तृतीय किमुक्तं महोदय तृतीय न श्रोतुं इच्छाम्यहं श्रोतुम् अहं श्रोतुम् इच्छामि किम् इच्छामि श्रोतुम् एतत् एतत् इत्युक्ते एतत् सर्वं पूर्वम् उक्तं सर्वा प्रश्नाः पृष्टाः अत्र गुणाः सङ्कीर्तिताः आत्मवान् सर्वम् अस्ति अत्र एतत् सर्वम् एतद् श्रोतुम् इच्छामि अहं अहम् एतत् अनन्तरं परं कौतूहलं किमे वेरि क्यूरियस् परम् इत्युक्ते किं परं परम् इस् परं कौतूहलं श्रेष्ठं परम् अब्सोल्यूट् परम् इति बहु अत्यन्तं बहु कौतूहलं परमम् इति परमं कौतूहलं ऐम् वित् क्यूरियासिटि इच्छुकः जिज्ञासुः ज्ञातुं बहु इच्छुकः इच्छाति बहु इच्छा हि मे कौतूहलं हि मे परं कौतूहलं हि हि मे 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 अस्य अर्थः मम मह्यं मम कौतूहलमस्ति मम जिज्ञासा अस्ति एतत् श्रोतुम् अनन्तरं महर्षे त्वं समर्थोऽसि ज्ञातुम् एवं नरं नरम् समर्थोऽसि इस् टेल् मी रिलेट् टु मी रिलेट् टु मी समर्थोऽसि शक्तः समर्थः शक्तः शक्तः इति
महर्षे त्वं समर्थः असि महर्षि त्वं समर्थः असि हे महर्षे त्वं समर्थः समर्थः इत्युक्ते किम् समर्थ इस् केपबल् समर्थः असि यु आर् केपबल् यु आर् शक्तः ज्ञातुं ज्ञातुम् एवं विधम् Okay. So you are capable of knowing. Evam vidham. Naram. Evam vidham. Ichhami. Vidham. Okay. You are capable of knowing about this person. एतदिच्छाम्यहं श्रोतुं परं कौतूहलं मिमे इति एकं वाक्यं समाप्तं तत्र इति अहं श्रोतुम् एतदिच्छामि परम् अत्यन्तं कौतूहलम् अस्ति मे अनन्तरं महर्षे हे महर्षे महर्षिः कः नारदमहर्षि त्वं समर्थः असि त्वं योग्यः त्वं शक्तः असि किं कर्तुं शक्तः सः किं कर्तुं समर्थः ज्ञातुं समर्थः ज्ञातुं समर्थः किं ज्ञातुं समर्थः एवं विधं नरं ज्ञातुं समर्थः किं ज्ञातुम् एवमिधं नरम् ईदृशं नरम् ईदृशं कीदृशम् ईदृशम् इत्युक्ते कीदृशम् श्रोतुम् इच्छा कौतूहलम् परं एतत् विधं नरम् न न उपरि द्वे श्लोके कः गुणः पृच्छति तादृशं नरम् तादृशं नरम् द्वितीयमान् एवम् इदम् ईदृशं नरं नरः कीदृशः अस्ति नरः पुरुषः कीदृशः अस्ति कीदृशः अस्ति एतत् सर्वम् उक्तमस्ति उपरि प्रश्नाः सन्ति चारित्र्येण को युक्त अतः गुणवान् वीर्यवान् धर्मज्ञ कृतज्ञ सत्यवाक्यः दृढव्रतः अस्ति एतत् सर्वं चरित्रवान् सर्वहितः सर्वभूतहितः विद्वान् समर्थः प्रियसुन्दरः आत्मवान् जितक्रोधः धीमान् अनसूयकः जातरोषके संयुगे युद्धे अपि सर्वभयङ्करः देवानामपि भयङ्करः इति श्रोतुमिच्छामि महर्षे त्वमेव समर्थः त्वमेव जानासि तं ज्ञातुम् एवं यथं नरं नरं नरम् अस्य अर्थः मनुष्यः मनुष्यः परन्तु नरम् अस्य मनुष्य इत्युक्ते तस्य उत्पत्तिः निष्पत्तिः कथं भवति मनुष्यः मनुजः इति मनोः जातः मनुष्यः मनुः पूर्वजः आसीत् मनु स्वयंभो मनो इत्यादि मनवः सन्ति तत्र तेषां सन्ततिः मनोः सन्ततिः मनुष्यः मनुजः इति नरम् इति प्रयोग अत्र कृतमस्ति कृतः प्रयोगः पदप्रयोगः नरम् इति मनुष्य इति न कृतम्
नरम नश्यति सह नरम पूर्वमिति चर्चा जाता नश्यति न नरम गु ज्ञाने यः ज्ञान ज्ञानी अस्ति सः नर नरम इति अर्थः धातु कः महोदय नृ नृ ओ ओके नृ इति नामपदमस्ति धातु कः इति दृष्टं नृ इति नृ एव धातु अपि अस्ति अत्र नरति इति नये नरति इति नृ इत्युक्ते हौ डु यु रैट् इट् महोदय द धातु नृ या नृ ओके नृ यः यस्मिन् नयः अस्ति अथवा ज्ञानमस्ति इति सः नरः अष्टाध्यायी मध्ये नृ धातु न दृश्यते इट् इस् डबल् ऐ जस्ट् चेक् इट् दट् टु काम लैक् टु कर्व्स् आर् देर् बिलो न महोदय इन्स्टेड् आफ् वन् नृ इट्स् लैक् नृ दीर्घरु आम् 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 दीर्घरु वाचस्पत्यं तथा दीर्घरु नास्ति भवेत् ओ पश्यामि पुनः अनन्तरं अस्तु धन्यवादः धन्यवादः नमस्कारः धन्यवादः महोदय धन्यवादः